लायटर कशी आहे? शांत बघ. लायलो. लायलो हो. पिशवी आलो कशी? ॐ जामिगुं गिरिरङ्गहसे विवयसवे देवागिरिरतां गुरुपाहि पुरुगं जगत्। ॐ साम्ब सदाशिवाय नमः। पाद्यं समर्पयामि। अर्घ्यम् ॐ शिवेन वचसा गिरिशाशावदामसि यदानः सर्वविजगदैत्मगोमणः। ॐ साम्ब सदाशिवाय नमः। अर्घ्यं समर्पयामि। आत्मनीयम् ॐ अद्यवोचदधिवक्ता प्रथमो दैव्यो विगता अये च सर्वाण्यं वयं सर्वाजयातुराण्यो जगाति परासु। ॐ साम्ब सदाशिवाय नमः। आत्मनीयं समर्पयामि शुद्धजलस्नानम् ॐ असो यसाम्रो अरुणौ तव भ्रो सुमङ्गलः देशेन पूर्णादिशोदिक्षुरिगाः सात्रयो वेगागुमेरैमहे। शुद्धजलस्नानं समर्पयामि। मया स्नानम् ॐ पया पयोगदीषु पयोदिव्यन्तरिक्षे पयोदाः पयस्वतीः प्रदिशः सन्तु भयम्। त्र्यम्बकं सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमाभृतात्। ॐ दधिक्रावणो अकारिकं विष्णोरस्वस्य वाणिनो मुखाकरतृण आयुगुं कितारिकः। ॐ भगवती भवानी शङ्कराभ्यां नमः। स्नानं समर्पयामि। स्नानं ते शुद्धोदकं समर्पयामि। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवदनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ क्रीडां मामिक्षे कृतमस्य यो निर्कृते श्रितो कृतमवस्य रामावदमावामाधयस्व स्वाहा कृतं भृगवक्षीरव्यं स्नानं समर्पयामि। स्नानं ते शुद्धोदकं समर्पयामि। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुटिवदनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। मधुस्नानं मधुमधुगुरयः मधुद्यौरसुरः पिता मधुमानो वनस्पति मधुमान् मधुसूर्या मादीर्घाको भवन्तु नः। स्नानं ते शुद्धोदकं समर्पयामि। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवदनं वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्नानम् ॐ अपागो रसमुदयसगो सूर्ये सन्दगो समाहितम् अपागो रससयो रसं भोगिनामुदममुयामृन्द्राय त्वायुषं गृणामेकदेयो निरिन्द्राय त्वायुषतमम्। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवदनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ पञ्चनद्याः सरस्वतीमपि जयन्ति ततो सरस्वती तु पञ्चदासो देशे भवत्सरितः। पञ्चामृतं मया नीतं मयोदधिकृतं मधुशक्राज समायुधं शृणादं प्रतिक्रियताम्। सविदुः प्रसवे शिरोर्बाहुभ्यां भूषो हस्ताभ्याम्। सर्वशुद्धवालो मणिवालस्वाशिनः श्वेताक्षो गुणस्ति रुद्राय पशुपतये कर्णायाम अवलिप्तानुद्राणवो रूपा पारजन्या। महाभिषेकः या बेचा वो गिनाली अब वो चलो। まだいき。ॐ भगवते भवानी शङ्कराभ्यां नमः। महाभिषेकः। नहीं नहीं।